मितव्ययस्य रहस्यम्। गणेशः गङ्गाधरश्च आत्मीयौ सुहृदौ। आबाल्यात् तयोः महती मैत्री। यदा तौ तरुणौ जातौ तदा उदरपोषणार्थम् उद्योगस्य अन्वेषणम् आरब्धवन्तौ। तत्समये तद्ग्रामपरिसरे महान् क्षामः आसीत्। अतः तौ निश्चितवन्तौ यत् समृद्धं पूर्वतटीयं कञ्चित् देशं गत्वा उद्योगान्वेषणं करणीयम् इति। मित्र, मनुष्यस्य उदरपोषणार्थं कियत् अन्नम् आवश्यकम्? अल्पं खलु? यदि यावत् आवश्यकं तावत् एव व्ययं कुर्वन्तः परिश्रमेण कार्यं कुर्याम तर्हि प्रतिमासं किञ्चित् धनं सञ्चितं भवेत् एव। तत् एव मूलधनत्वेन उपयुज्य वाणिज्यम् आरब्धं चेत् जीवनं सुखमयं भवेत् इति अवदत् गङ्गाधरः। भवतु नाम, आवां मितव्ययेन जीवनं यापयाव इति अङ्गीकारं सूचितवान् गणेशः। ततः उभौ अपि गृहात् निर्गतवन्तौ। केषाञ्चित् दिनानाम् अनन्तरं ताभ्यां पूर्वतटीयः कश्चन देशः प्राप्तः। स च देशः सुसमृद्धः आसीत्। अतः तयोः महान् सन्तोषः जातः। उभौ अपि नगरं प्राप्तवन्तौ। नगरे वाणिज्यादिकव्यवहारः उत्तमः आसीत्। तौ निर्णीतवन्तौ आवां पृथक् पृथक् गत्वा कार्यं कृत्वा स्वस्य भागस्य परीक्षां करवाव। स्वावलम्बिता एव श्रेयसे इति। एतस्य अनुगुणं तौ पृथक् भूय निर्गतवन्तौ। गणेशः कांश्चन मासान् श्रद्धया कार्यं कुर्वन् धनं सम्पादितवान्। मितव्ययजीवनं करणीयम् इति यः सङ्कल्पः आसीत् तदनुगुणम् एव सः प्रतिदिनम् अन्नं शुष्कान् मीनान् च खादन् दिनानि यापयति स्म। एकदा गणेशस्य मनसि विचारः आगतः, मितव्ययः करणीयः इति सिद्धान्तः रमणीयः एव, किन्तु एतदर्थं कति दिनानि एवं नीरसं भोजनं कर्तुं शक्येत? कदाचित् वा कुक्कुटमांसादिकं खादनीयम् एव इति। अतः एकदा सः कुक्कुटं क्रीत्वा पक्वा खादितवान्। ततः महती तृप्तिः प्राप्ता तेन। सः निर्णीतवान्, यदि तृप्तिकरं भोजनं जीवने न भवेत् तर्हि मितव्ययेन किं वा साधितं स्यात् इति। अतः सः प्रतिदिनं कुक्कुटमांसस्य खादनम् आरब्धवान्। कदाचित् तस्य मनसि भावना आगता, अहं मितव्ययनियमं भञ्जितवान् अस्मि इति। अतः सः पुनरपि अन्नशुष्कमीनयोः खादनम् आरब्धवान्। किन्तु प्रतिदिनं कुक्कुटमांसस्य स्मरणं भवति स्म तस्य। अन्ते सः कुक्कुटमांसखादनलोभं जेतुम् अशक्नुवन् उत्तमभोजनसेवनम् आरब्धवान्। भोजनानन्तरं देहालस्य कारणतः निद्रा प्राप्यते स्म। ततः आलस्यं प्रवृद्धम्। अतः प्रतिदिनं परिश्रमकरणे उत्साहः न दृश्यते स्म। एवम् अल्पे एव काले सञ्चितं धनं सर्वं व्ययीकृतवान् सः। परिश्रमस्य अभावात् आयः न भवति स्म। अतः प्रतिदिनं सामान्यभोजनार्थम् अपि तेन कष्टम् अनुभोक्तव्यम् आपतितम्। गङ्गाधरः तु मितव्ययनियमं श्रद्धया कुर्वन् धनं सम्पादितवान्। तद्धनं मूलधनत्वेन विनियुज्य वाणिज्यम् आरब्धवान्। श्रद्धा परिश्रम कौशलादीनां कारणतः तदीयं वाणिज्यं प्रवृद्धम्। सः भूमिं क्रीत्वा कृषिम् अपि आरब्धवान्। ततः अपि आयः प्रवृद्धः। उत्तमं गृहं क्रीत्वा काञ्चित् योग्यां कन्यां परिणीय तृप्तिकरं जीवनं यापितवान् सः। कदाचित् गणेशः ज्ञातवान् यत् अहम् इव रिक्तहस्ततया नगरम् आगतः गङ्गाधरः इदानीं सुखमयं जीवनं यापयन् अस्ति इति। अतः सः साहाय्यं प्राप्तुम् इच्छन् गङ्गाधरस्य गृहम् अन्वेष्य गतवान्। गङ्गाधरं दृष्ट्वा सः अवदत्, भाग्यं मम अवञ्चयत्। अतः अहं धनं सम्पादयितुं न शक्तः। प्रतिदिनम् अन्नशुष्कमेनादिकं प्राप्तुम् अपि न शक्नोमि अहम् इति।
मित्र, अलं खेदेन। भवता प्रतिदिनम् अन्नं शुष्कमीनाः च यथा प्राप्येरन् तथा व्यवस्थाम् अहं करिष्यामि। स्वावलम्बी भवतु भवान् यावत् शीघ्रम्। इति उक्त्वा गङ्गाधरः गणेशाय स्वगृहपरिसरे एव कुटीरं निर्माय वासार्थं व्यवस्थां कल्पितवान्। प्रतिदिनं तस्य गृहं प्रति अन्नं शुष्कमीनान् च प्रेषयितुम् उद्युक्तः सः। कानिचन दिनानि अतीतानि। गङ्गाधरः गणेशम् आहूय अवदत्, मित्र, प्रतिदिनं शुष्कमीनानां खादनतः नीरसता अनुभूतमाना स्यात् भवता। अतः अस्माकं वाटिकायां स्थितं लघुतिन्त्रिणीवृक्षं भवते दास्यामि। तस्य पर्णानि प्रतिदिनं पाके योजयतु। तेन पाकः रुचिकरः स्यात् इति। गणेशः तदनुगुणम् एव एकं लघुतिन्त्रिणीवृक्षं स्वकीयं कृत्वा तस्य पर्णतः पाकम् आरब्धवान्। तेन पाके रुचिः प्रवृद्धा। किन्तु अल्पे एव काले स च वृक्षः पर्णहीनः जातः। तदा गणेशः गङ्गाधरसमीपं गत्वा वदत्, भवता दत्ते तिन्त्रिणीवृक्षे इदानीं पर्णानि नासन्ति। भवतः वाटिकायां तिन्त्रिणीवृक्षाः सन्ति बहवः। किम् अहम् अन्यस्मात् वृक्षात् पर्णानि स्वीकरवाणि इति। अस्तु, अद्य आरभ्य भवान् एकस्मात् महावृक्षात् पर्णानि स्वीकरोतु इति। पुनः कानिचन दिनानि अतीतानि। गङ्गाधरः गणेशम् आहूय अपृच्छत्, यस्मात् वृक्षात् भवान् पर्णानि अवचिनोति सः एतावता पर्णरहितः तु न खलु इति। मित्र, सः कथं पर्णरहितः भवेत्? दिने एकवारम् एकस्मिन् भागे कानिचन पर्णानि अवचिनोमि अहम्। सप्ताहाभ्यन्तरे तत्र नूतनपर्णानि उत्पद्यन्ते। अतः पर्णराहित्यं सर्वथा न भवति तस्मिन् वृक्षे इति अवदत् गणेशः। तदा गङ्गाधरः अवदत्, मित्र, मम भवतः च कार्ये अन्तरम् एतत् एव। यदा भवतः आयः अल्पः आसीत् तदा एव भवान् व्ययम् आरब्धवान्। ततः लघुतिन्त्रिणीवृक्षस्य पर्णानि इव भवतः धनं समाप्तम्। अहं धनं वर्धितवान्, अनन्तरं मया व्ययः आरब्धः। अतः प्रतिदिनं व्यये कृते अपि महातिन्त्रिणीवृक्षे पर्णानि इव मम कोशे धनाभावः कदापि न दृश्यते इति। मित्र, योग्यः पाठः बोधितः भवता। अद्य एव अहं भवतः सम्पादनस्य अवलम्बनं परित्यजामि। स्वावलम्बी सञ्जीवन् धनं प्रभूतं सङ्गृह्य एव व्ययस्य आरम्भं करिष्यामि इति वदन् गणेशः तस्मिन् एव दिने दृढसङ्कल्पं कृतवान् यत् गङ्गाधरेण सूचितं मार्गम् एव अनुसरिष्यामि इति। कथा समाप्ता।